सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। परोपकाराय बुद्धेः उपयोगः। काचित् वृद्धा विकलाङ्गा सा सचक्रासन्दे उपविश्य सा उद्याने स्थितानां पुष्पाणाम् अवलोकने मग्ना। विकलाङ्गा सा स्वस्य आसन्दम् अग्रे सारयितुं महत् कष्टम् अनुभवति। उद्यानं द्रष्टुम् आगतेषु कोऽपि तस्याः साहाय्यं करोति। जार्ज नाम कश्चित् दूरात् एव एतत् सर्वम् अपश्यत्। सः ताम् उपसर्प्य अपृच्छत्, आर्ये, उद्यानस्थानां पुष्पाणां दर्शने भवत्याः एतावती आसक्तिः किमर्थम् इति। तदा वृद्धा अवदत्, वत्स, अहो निसर्गसौन्दर्यं, भगवता कतिविधानि वर्णमयानि पुष्पाणि सृष्टानि। एतस्य वर्णवैभवस्य अवलोकनात् भासते यत् वयम् एव भाग्यशालिनः इति। वृद्धायाः कथनात् आकृष्टः जार्जः ताम् उद्याने सर्वत्र अनयत्। तदवसरे मार्गस्य निम्नोन्नतताकारणतः वृद्धा पीडाम् अनुभवति स्म, यतः आसन्दस्य चक्रं लोहमयम् आसीत्। एतस्याः वृद्धायाः पीडां परिहर्तुं कः मार्गः इति सः अचिन्तयत्। यदि चक्रं परितः रबर् पट्टिका योज्येत तर्हि आसन्दकम्पनं न्यूनं भवेत् इति विचिन्त्य सः आपणात् रबर् पट्टिकाम् आनीय आसन्दस्य चक्रयोः अयोजयत्। एतस्मात् वृद्धायाः आसन्दकम्पनजन्या पीडा अपगता। सा सन्तोषेण तम् अवदत्, वत्स, भवतः मम च न पूर्वपरिचयः, तथापि परोपकारभावेन बुद्धेः उपयोगं कृत्वा भवता मम पीडायाः परिहाराय उत्तमः उपायः अन्विष्टः। चिरञ्जीव वत्स, ख्यातिमान् भव इति। अयमेव जार्जः अग्रे यानचक्रनिर्माणतन्त्रज्ञानं विकस्य डन्लप् टयर् कम्पनी इत्येतां संस्थां प्रतिष्ठाप्य कार्यानादीनां चक्राणि निर्माय ख्यातिमान् जातः।